श्री सीतारामचन्द्राभ्यां नमः। श्रीमद् वाल्मीकि रामायणं बालकाण्डं द्वितीयः सर्गः। नारदस्य तु तद्वाक्यं श्रुत्वा वाक्यविशारदः पूजयामास धर्मात्मा सह शिष्यो महामुनिम्। यथावत् पूजितस्तेन देवर्षिर्नारदस्तथा आपृच्छ्येवाभ्यनुज्ञातः स जगाम विहायसम्। समुहूर्तं गते तस्मिन् देवलोकं मुनिस्तदा जगाम तमसा तीरं जाह्नव्यास्त्वविदूरतः। स तु तीरं समासाद्य तमसाया मुनिस्तदा शिष्यमाहस्थितं पार्श्वे दृष्ट्वा तीर्थमकर्दमम्। अकर्दममिदं तीर्थं भरद्वाजनिशामय रमणीयं प्रसन्नाम्बु सन्मनुष्यमनो यथा। न्यस्यतां कलशस्तात दीयतां वल्कलं मम इदमेवावगाहिष्ये तमसा तीर्थमुत्तमम्। एवमुक्तो भरद्वाजो वाल्मीकेन महात्मना प्रायच्छत मुनेस्तस्य वल्कलं नियतो गुरोः। सशिष्यहस्तादादाय वल्कलं नियतेन्द्रियः विचचारः पश्यस्तत् सर्वतो विपुलं वनम्। तस्याभ्यासे तु मिथुनं चरन्तमनपायिनं ददर्श भगवांस्तत्र क्रौञ्चयोश्चारुनिःस्वनम्। तस्मात्तु मिथुनादेकं पुमांसं पापनिश्चयः जघान वैरनिलयो निषादस्तस्य पश्यतः। तं शोणित परित्ताङ्गं चेष्टमानं महीतले भार्या तु निहतं दृष्ट्वा रुराव करुणां गिरम्। वियुक्ता पतिना तेन द्विजेन सहचारिणा ताम्रशीर्षेण मत्तेन पत्रिणा सहितेन वै। तथाविधं द्विजं दृष्ट्वा निषादेन निपातितं ऋषेर्धर्मात्मनस्तस्य कारुण्यं समपद्यत। ततः करुणवेदित्वात् अधर्मोऽयमिति द्विजः निशाम्य रुदतीं क्रौञ्चीम् इदं वचनम् अब्रवीत्। मा निषाद प्रतिष्ठामा त्वं गमः शाश्वती समाः यत्क्रौञ्चमिथुनादेकम् अवधिः काममोहितम्। तस्येत्थं ब्रुवतश्चिन्ता बभूव हृदि वीक्षतः शोकार्तेनास्य शकुनेः किमिदं व्याहृतं मया।
चिन्तयन् स महाप्राज्ञश्चकारमतिमान् मतिम् शिष्यं चैवाब्रवीद्वाक्यम् इदं स मुनिपुङ्गवः पादबद्धोऽक्षरसमस्तन्त्रीलयसमन्वितः शोकार्तस्य प्रवृत्तो मे श्लोको भवतु नान्यथा शिष्यस्तु तस्य ब्रुवतो मुनेर्वाक्यमनुत्तमम् प्रतिजग्राह सन्तुष्टस्तस्य तुष्टो भवन्मुनिः सोऽभिषेकं ततः कृत्वा तीर्थे तस्मिन् यथाविधि तमेव चिन्तयन्नर्थम् उपावर्तत वै मुनिः भरद्वाजस्ततः शिष्यो विनीतः श्रुतवान् गुरोः कलशं पूर्णमादाय पृष्ठतोऽनुजगामः सप्रविश्याश्रमपदम् शिष्येण सह धर्मवित् उपविष्टः कथाश्चान्याश्चकार ध्यानमास्थितः आजगाम ततो ब्रह्मा लोककर्ता स्वयं प्रभुः चतुर्मुखो महातेजा द्रष्टुं तं मुनिपुङ्गवम् वाल्मीकिरथतं दृष्ट्वा सहसोत्थाय वाग्यतः प्राञ्जलिप्रयतो भूत्वा तस्थौ परमविस्मितः पूजयामास तं देवं पाद्यार्घ्यासनवन्दनैः प्रणम्य विधिवश्चैनं पृष्ट्वा चैव निरामयम् अथोपविश्य भगवान् आसने परमार्चिते वाल्मीकये च ऋषये सन्दिदेशासनं ततः ब्रह्मणा समनुज्ञातः सोऽप्योपाविशदासने उपविष्टे तदा तस्मिन् साक्षाल्लोकपितामहे तद्गतेनैव मनसा वाल्मीकिर्ध्यानमास्थितः पापात्मना कृतं कष्टं वैरग्रहणबुद्धिना यत्तादृशं चारुरवं क्रौञ्चं हन्यादकारणात् शोचन्नेव पुनः क्रौञ्चिम् उपश्लोकमिमं जगौ पुनरन्तर्गतमना भूत्वा शोकपरायणः तमुवाच ततो ब्रह्मा प्रहसन्मुनिपुङ्गवम् श्लोक एवास्त्वयं बद्धो नात्र कार्या विचारणा मच्छन्दादेव ते ब्रह्मन् प्रवृत्ते यमसरस्वती रामस्य चरितं कृत्स्नं कुरु त्वं ऋषिसत्तमा धर्मात्मनो भगवतो लोके रामस्य धीमतः वृत्तं कथय धीरस्य यथा ते नारदाच्छ्रुतम् रहस्यं च
प्रकाशं च यद्वृत्तं तस्य धीमतः रामस्य सह सौमित्रे राक्षसानां च सर्वशः वैदेह्याश्चैव यद्वृत्तं प्रकाशं यदि वारहः तच्चाप्यविदितं सर्वं विदितं ते भविष्यति न ते वागनृता काव्ये काचिदत्र भविष्यति कुरु राम कथां पुण्यां श्लोकबद्धां मनोरमां यावत् स्थास्यन्ति गिरयः सरितश्च महीतले तावत् रामायण कथा लोकेषु प्रचरिष्यति यावत् रामस्य च कथा त्वत्कृता प्रचरिष्यति तावत् ऊर्ध्वम् अधश्च त्वं मल्लोकेषु निवत्स्यसि इत्युक्त्वा भगवान् ब्रह्मा तत्रैवान्तरधीयत ततः सशिष्यो भगवान् मुनिर्विस्मयमाययौ तस्य शिष्यास्ततः सर्वे जगुः श्लोकमिमं पुनः मुहुर्मुहुः प्रीयमाणाः प्राहुश्च भृशविस्मिताः समाक्षरैश्चतुर्भिर्यः पादैर्गीतो महर्षिणा सोऽनुव्याहरणाद्भूयः शोकः श्लोकत्वमागतः तस्य बुद्धिरियं जाता महर्षेर्भावितात्मनः कृत्स्नं रामायणं काव्यम् ईदृशैः करवाण्यहम् उदारवृत्तार्थपदैर्मनोरमैस्तदास्य रामस्य चकार कीर्तिमान् समाक्षरैः श्लोकशतैर्यशस्विनो यशस्करं काव्यमुदारदर्शनः तदुपगतसमाससन्धियोगम् सममधुरोपनतार्थवाक्यबद्धम् रघुवरचरितं मुनिप्रणीतम् दशशिरसश्च वधं निशामयध्वम्